व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्य महाभाष्यव्याख्याने। साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य प्रथमाह्निकस्य तत्रापि स्त्रियाम् इति सूत्रस्य विचारः प्रचलति। पूर्वदिने अयं विचारः सञ्जातः यत् पुल्लिंग विषये, स्त्रीलिंग विषये, नपुंसकलिंग विषये ये गुणाः सन्ति सत्व रजस तमसः तेषाम् एव तत्र यत् स्वरूपं वर्तते तदनुसारेण पुल्लिंग शब्दस्य स्त्रीलिंग शब्दस्य नपुंसकलिंग शब्दस्य निर्धारणं कर्तुं शक्नुमः। अतएव अत्र प्रश्नः यः कथा यद्युभयं सर्वत्र कुतो व्यवस्था तस्मिन् विषये इति प्रश्नविषये भगवान् भाष्यकारः समाहितवान् विवक्षातः। तत्र विवक्षया सर्वं भवति। यतो हि आविर्भाव तिरोभाव स्थितीनां विवक्षानुरोधेन लिंगत्वस्य आश्रयणं भवति। तर्हि तत्र प्रश्नः वक्तुमर्हति लिंगवत्वाश्रयणे सर्वेषां पदानां सर्वलिंगबोधकत्वापत्तिः स्यात् इति विषये उच्यते कस्य विवक्षा भवति इति विषये चिन्तनं वर्तते। अत्र लौकिक विवक्षया इति ज्ञातुं वर्तते। विवक्षातः अर्थात् लौकिक विवक्षया। अतएव कैयटः प्रतिपादयति लोकव्यवहारानुवादिनी विवक्षा आश्रियते न तु प्रयोक्त्री। प्रयोक्तुः या विवक्षा सा नापेक्षते। लोकव्यवहारः यः यादृशः भवति तो लोकव्यवहारस्य अनुवादिकी या विवक्षा वर्तते सा एव अत्र आश्रियते, न तु प्रायोक्त्री विवक्षा आश्रियते। प्रायोक्त्रीणां प्रयोक्तुः इयं प्रायोक्त्री अर्थात् उच्चारणकर्तुः तत्र विवक्षा तत्र नापेक्षते। अपुति लोकव्यवहार अनुवादिनी ये विवक्षा आश्रियते। अत्र प्रमाणं किमस्ति एतद्विषये कैयटः भर्तृहरिकारिकां प्रस्तौति। सन्निधाने निमित्तानां किंचिदेव प्रवर्तकं यथा तक्षादि शब्दानां लिंगेषु नियमस्तथा भावतत्त्वविदाः श्रेष्ठाः शब्दार्थेषु व्यवस्थिताः यद्यद्धर्मे गतामेति लिंगं तत्तत् प्रचक्षते। किं तात्पर्यम्? कारिकाद्वयस्य निमित्तानां सन्निधाने
किंचिदेवे प्रवर्तकम भवति। यदा निमित्तानां सन्निधानं जायते तेषां न किंचिदेव प्रवर्तकम भवति। यथा तक्ष शब्दः, तक्ष शब्दः कस्य कृते प्रयुज्यते? यः तक्ष कार्यं करोति, तक्षणो छेदनादि कार्यं कर्तनादि कार्यं करोति, तत्र एधसां तस्य कृते सः प्रयोगः हो जायते। एवमेव लिंगस्यापि नियमः वर्तते। यः पुल्लिंग शब्दः तत्र तादृशं कार्यं दृश्यते लोके, तेन रूपेण तस्य तत्र नियमः भवति। तर्हि कथम एतेषां शब्दानां प्रयोगः भवति? यतो हि ये शिष्टाः वर्तन्ते ते साधारणाः न भवन्ति। भावतत्त्वविदः शिष्टाः, शिष्टाः पदार्थानां यः भावानां पदार्थानां यत् तत्त्वं तं तत्त्वं ते विदन्ति। अत्र सत्त्वस्य आधिक्यं वर्तते, या रजसः आधिक्यं वर्तते, तमः आधिक्यं वर्तते। तो रजस्तमसां यत्र आविर्भावः नाम आधिक्यं, यतो हि एतेषां काचन स्थितिः वर्तते। तिरोभावः, आविर्भावः, स्थितिः। अतएव तत्र उपचयः अपचयः स्थिति इत्यपि उच्यते। अग्रे तत्र अग्रे भी विचारः भवति, तो केवल एतदेव नास्ति। तो भावतत्त्वविदाः शिष्टाः शब्दार्थेषु व्यवस्थिताः, ते शिष्टाः शब्दार्थेषु, शब्द अस्य शब्दस्य अयमेव अर्थः, अयं शब्दः पुल्लिंगो वा स्त्रीलिंगो वा नपुंसकलिंगो वा एतस्मिन् विषये ते व्यवस्थिताः वर्तन्ते प्रयोग विषये। यतो हि ते पदार्थानां यानि तत्त्वानि तानि तत्त्वानि ते विदन्ति सम्यक्तया। तो यद्यद्धर्मे अंगतामेति, तो यत् यद्धर्मे अंगतामेति तत्तत् लिंगं प्रचक्षते। तो यस्मिन् पदार्थे यस्य यस्य धर्मः वर्तते, पुंस्त्वधर्मः वर्तते, स्त्रीत्वधर्मः वर्तते, नपुंसकत्वधर्मः वर्तते, तस्मिन् तस्मिन् शब्दे तस्य तस्य लिंगस्य व्यवहारः तैः क्रियते इत्यर्थः। एवं रूपेण एतस्याः कारिकायाः तात्पर्यं जायते। अतएवत्र भावतत्त्वविदः इत्यस्य कः अर्थः इति विषये तत्र नागेशभट्टः प्रतिपादयति ब्रह्म तत्व साक्षात्कारवन्तः इत्यस्य अर्थः। यदि भाव शब्दः पदार्थवाची वर्तते, भावतत्त्वविदः पदार्थतत्त्वविदः इति वक्तुं शक्यते, किन्तु केवलं पदार्थ इति कृत्वा यद्यपि सामान्य रूपेण ये अन्य दार्शनिकाः ते पदार्थत्वेन समेषां ग्रहणं कुर्वन्ति। यथा नैयायिकाः, वैशेषिकाः, तेषां सिद्धान्ते ईश्वरोऽपि कश्चन पदार्थः एव, जीवोऽपि कश्चन पदार्थः एव। यतो हि तत्र द्रव्यगुणकर्म सामान्य विशेष समवाया भावः इत्यत्र तत्र द्रव्याणि पृथिव्यत्येजो वायुवाकाशकालत्विकात्म मनांसि। अत्र आत्मत्वेन द्रव्य विषय चिन्तनं भवति। आत्मा द्विविधः, परमात्मा आत्मा च परमात्मा च इत्यनेन तत्र ईश्वरः तत्र ज्ञायते। अतः पदार्थत्वेन द्रव्यत्वेन तस्य ग्रहणं भवति। फलतः तत्र भावतत्त्वविदः पदार्थतत्त्वविदः इत्युक्ते ईश्वरस्यापि ब्रह्मणापि भवति। किन्तु अत्र भाव इति पदेन ब्रह्मणः कथं ग्रहणं भवति इति विषये
नागेश प्रतिपादयति ब्रह्म तत्व साक्षात्कारवन्तः निरूपपद भावपदस्य ब्रह्मणि रूढेः। निरूपपद तो निर्गतः निर्गतम उपपदम यस्मात् इति निरूपद एवं भूतः यह भावपद ये निर्भूतम यद भावपदम तद ब्रह्मणि रूढ़म वर्तते। निरूपद भावपदस्य ब्रह्मणि रूढेः शिष्टाः ते शिष्टाः शब्दार्थेषु व्यवस्थिताः। कथम शब्दार्थेषु व्यवस्थिताः? प्रमाणत्वेन व्यवस्थिताः। तेषां प्रयोग यद यद लिंगम धर्मे अंगताम एति तत्शब्दस्य तत्तत् लिंगम भवति। येषां शब्दानां यल् लिंगम् उपादाय शिष्टाः साधुत्व ज्ञानपूर्वकं धर्मजनकत्व बुद्ध्या प्रयोगं कुर्वन्ति तेषां शब्दानां तदेव लिंगम इति निश्चीयते। इत्थं नागेशभट्टः तस्य व्याख्यानं कृतवान्। अत्र एतस्मिन् विषये अग्रेपि समाधानं वदति। तस्योक्तौ लोकतो नाम शिष्टोक्तात् तस्य लिंगस्य प्रतिपादने तस्योक्तौ शिष्टोक्तौ वचने लोकतः नाम एतद् भवति स्त्री इयं स्त्री अयं पुमान् इदं नपुंसकमिति। व्यवस्था तत्र लोकतः ज्ञायते। तस्योक्तौ लोकतः नाम अर्थात् लोकतः व्यवस्था भवति। गुणो वा लुपि युक्तवत् अन्य समाधानं वदति। वर्धृकादिषु भूयान् परिहारः गुणो वा लुप युक्तवत्। यथा अत्र लुप युक्तवत् व्यक्तिवचने इत्येवमत्र गुणः भवति। यथा अत्र चञ्चा इव चञ्चा इत्यत्र इवेन प्रतिकृतौ इति सूत्रेण कर प्रत्यय कृत्यस्य लोपः भवति। तेन चञ्चा चञ्चा एव भवति। एवं भ्रकुंशादिषु स्तन केशादि मत्व लक्षण लिंगाभ्यां यह तत्र इयं विस्तृत्याकारकः यह व्यवहारः तस्य त्यागः भवति। चञ्चादिषु इति विषये तत्र तस्य अपरित्यागः अपि तत्र शास्त्र दृष्ट्या तस्य लिंग सिद्धिः जायते। गुणो वा लुप युक्तवत् इत्यत्र गुण शब्दः यः वर्तते सः लिंगस्य बोधकः वर्तते। तो एवं अनेन ज्ञायते यत् कार्यम् अतिदिश्यमानं वर्तते तद् विरुद्ध कार्यस्य ग्रहणं तत्र न भवति। कारण एतद् वचनं वर्तते अतिदिश्यमान विरुद्ध स्वकार्या भावः। एवमेव युक्तिवद् व्यक्तिवचन इत्यनेन ज्ञायते। अत्र लुपि सत्यपि तत्कार्यं दृश्यते। अग्रे तत्र विचारः भवति न चैतन्मन्तव्यं स्वमनीषिकया इत्युच्यते। अर्थात् स्वेच्छया तस्य शब्दस्य लिंग विशेषेण वयं व्यवहारं कर्तुं तत्र समर्थः न स्मः। कथमिति चेत् तत् अमन्यं स्यात्। न चैतन्मन्तव्यं स्वमनीषिकया उच्यते इति। यतो हि अत्र अग्रे आचार्यः कथयति पठिष्यति हि आचार्यः लिंगम अशिष्यम लोकाश्रयत्वात् लिंगस्य। लिंगम अशिष्यम अशिष्यम नाम शासनं कर्तुम् अयोग्यम्।
यतः कस्यापि शब्दस्य निश्चितं लिंगं न भवितुमर्हति। अर्थान्तरे तस्य प्रयोगस्य भिन्नलिङ्गरूपेण अपि प्रयोगः दृश्यते लोके। अतः लोकः यस्य यादृशं प्रयोगं करोति स शब्दः तल्लिङ्गकः भवितुमर्हति। अतएव अत्र लिङ्गमशेषं लोकाश्रयात् लिङ्गस्य इति अग्रे तस्य कथनं भवति। पुनः पठिष्यति एकार्थे शब्दान्यत्वात् दृष्टं हि लिंगान्यत्वम् अवयवान्यत्वाच्च। एक अर्थे कस्मिन् अर्थे शब्द तत्र भिन्नाः शब्दाः प्रयुज्यन्ते। तत्र एकः शब्दः कश्चन पुल्लिङ्गः भवति, कश्चिन् स्त्रीलिङ्गः भवति, कश्चिन् नपुंसकलिङ्गः भवति, अर्थस्तु एकः एव। एकार्थे शब्देन दृष्टं हि लिंगान्यत्वम् अवयवान्यत्वाच्च, अवयवान्यत्वाच्च अपि दृश्यते। संस्थाने स्त्यायते डष् स्त्री, दा स्त्री विषयस्त संस्थान विषय स्त्या धातोः अत्र ड्रट् प्रत्यय कृते सति स्त्री शब्दः निष्पद्यते। एवं शोङ् प्राणि प्रसवे इति धातोः अत्र डुम्सुन् प्रत्ययः या अत्र भवति सप् इति सु इति सकारस्य स्थाने पकारे कृते असुन् इति प्रत्यय कृते सति अत्र पुमान् इति शब्दः निष्पद्यते। तस्योक्तो लोकतः नाम, तस्य अर्थात तस्य विषये अत्र लोकतः एव एतस्य ज्ञानं भवति। गुणो वा यदि वा लुपि अथवा तत्र गुणस्यापि तत्र ज्ञानं भवति लुप् युक्तिवत् व्यक्तिवचने इतिवत्। एवं रूपेण या कारिका पूर्वम् एषा कारिका तत्र उपात्ता वर्तते तस्य विषये एव अत्र कथितं वर्तते। अत्र कैयटः किञ्चित् वक्ति लिंग व्यवस्थायां लोकः प्रमाणम्, लिंगमशिष्यं लोक अत्र भाष्ये यत् एकार्थ इति एकार्थे शब्दान्यत्वात् अनेन लिंग स्वरूपमपि लोकादेव ज्ञायते इत्युक्तं भवति। तत्र एकस्मिन्नेव अर्थे संस्थानादि सद्भावात् पुष्यः तारका नक्षत्रम्। तत्र संस्थाने स्त्यायते डट् इति अत्र तारका इति शब्दः प्रयुज्यते नक्षत्र विषये एव। एवं पुष्यः इति पुल्लिङ्गः शब्दः उच्यते, नक्षत्रम् इति नपुंसकलिङ्गः शब्दः उच्यते। एकस्मिन्नेव अर्थः संस्थानादि सद्भावात् तत्र पुष्यः इति तारका इति नक्षत्रम् इति लिंगत्रयस्य तादृशं दर्शनं वर्तते। शब्दान्यत्वात् लिंगान्यत्वम्, भिन्न शब्द प्रयोगे भिन्न लिंगत्वं वर्तते। स्तनकेशादि संबंधे तु लिंगे अभ्युपगम्यमानः एतन्न युक्तम्। स्तनकेशवती स्त्री चाल्लोमशः पुमान् इत्यादि रूपेण लिंगस्य ग्रहणम् अत्र न कर्तुं शक्यते। अग्रे यत् उच्यतम् अवयवान्यत्वच्च, यथा कुटी कुटीरः, कुटी शब्दस्य प्रयोगः भवति, कुटीर इति शब्दस्य प्रयोगः भवति। अत्र कुटीर इत्यत्र रेफः अधिकावयवत्वेन प्रयुक्तः वर्तते। रेफस्य अवयवस्य उपजने लिंगभेदः अत्र भवति। कुटी इति स्त्रीलिंगः, कुटीरः इति पुल्लिंगः। यद्यपि अविचारित रमणीयं लिंगमाश्रित्य वक्तारः शब्दान् उच्चारयन्ते श्रोतारस्य प्रतिपद्यन्ते, तथापि वस्तुतत्त्वनिर्णयः भाष्यकारेण कृतः इति यद् अन्यैः अभ्यध्यायि संस्थानादि लक्षणम् अलौकिकं लिंगम् इति तद् अपाकृतं भवति। तात्पर्यं किम्? कैयटस्य यत् यद्यपि अविचारित रमणीयं लिंगमाश्रित्य वक्तारः शब्दान् उच्चारयन्ति। अविचारित रमणीयम् इत्यत्र अविचारितम् इत्यस्य किं तात्पर्यम्? यथा आविर्भावः तिरोभावः स्थितिः एवं रूपेण आविर्भावात् वृत्तादिना अज्ञातमपि रमणीयं शब्दबलात् प्रतीतं लिंगमाश्रित्य शब्द व्यवहार दर्शनात्
नास्य विचारस्य प्रयोग सिद्धि एतस्य फलं भवितुमर्हति इति यद्यपि आचार्येण रमणीयं लिंगमाश्रित भक्ताः श्रद्धानुच्चारयन्ति श्रोतारस्य प्रतिपद्यन्ते श्रोतारः तादृशं ज्ञानं कुर्वन्ति तथापि वस्तुतत्त्वनिर्णयः भाष्यकारेण कृतः वर्तते भाष्यकारः तथा व्यवहारं करोति संस्थानादि लक्षणम अलौकिकम लिंगम यद्यपि संस्थानादि लक्षणम अलौकिकम लिंगम क्वचित दृश्यते नहीं उसे दर्शनम न भवति तथापि तत्स्वीक्रियते अतएव अत्र तस्य अलौकिकत्वं खट्प्राय स्त्री वृक्षाः पुमान् इत्यादि व्यवहारः अनुत्पन्ना हि तस्यापि लौकिकत्व प्रसादेन अलौकिकत्वम् अत्र निराकृतं भवति तत् अपाकृतं भवति निराकृतं भवति अलौकिकस्य लिंगस्य दर्शनेपि तत्र कश्चन दोषः न भवति इत्यर्थः एवं रूपेण अत्र प्रतिपादितम् अग्रे तावत् भाष्यकारः एतस्मिन् विषये विचारयति कथं पुनरिदं विज्ञायते स्त्रियां विधेयां टावादयः भवन्ति इति आहोषित स्त्री समानाधिकरणात् प्रातिपदिकात् भवन्ति स्त्रियां इत्यस्य अधिकारः वर्तते तत्र टावादयः यः वर्तन्ते तत् स्त्रियाम् इति यत् यः अधिकारः इति वर्तते तस्य कथं सम्बन्धः जायते यतो ज्ञात प्रातिपदिक प्रातिपदिकात् तस्यापि अत्र अनुवृत्तिः जायते तो स्त्रियाम् इत्यनेन सह प्रातिपदिकात् इत्यस्य सम्बन्धः कीदृशः भवति स्त्रियाम् अविधेयायां प्रातिपदिकात् टावादयः भवन्ति इत्यर्थः करणीयः अथवा स्त्री समानाधिकरणं यत् प्रातिपदिकं तस्मात् टावादयः भवन्ति इत्यर्थः करणीयः कः पक्षः ज्ञायन् स्त्रियाम् अविधेयायां प्रातिपदिकात् टावादयः भवन्ति इत्यर्थः स्वीकरणीयः यतो हि अजातष्टात् इति सूत्रं यथा वर्तते अजादिगण पठिताः अकारान्ताः ये शब्दाः या अकारान्तम् अजादिपठितं यत् प्रातिपदिकं तस्मात् टाप् भवति अत्र स्त्रियाम् इत्यस्य अधिकारः तर्हि स्त्रियाम् अविधेयायाम् अजादिगण पठितात् अकारान्ताद् वा प्रातिपदिकात् टाप् भवति इति अर्थः करणीयः अथवा स्त्री समानाधिकरणात् प्रातिपदिकात् टाप् प्रत्ययः भवति कः अर्थः एतस्य करणीयः तत्र प्रश्नं प्रतिप्रश्नं विदधाति कश्चात्र विशेषः अत्र प्रथमपक्षे कः विशेषः द्वितीयपक्षे च कः विशेषः अत्र कथमिति भाष्य पंक्तिमादाय कथं पुनरिदं विज्ञाते तत्र कैयटः कथयति स्त्री शब्दः शुक्लादि शब्दवत् गुणमात्रे गुणिनि च वर्तते गुणमात्रे अर्थात् शोभा रूप गुणवाचकोऽपि स्त्री शब्दः वर्तते लक्ष्मीवाचकः अपि वर्तते स गुणी अपि भवति अतः गुणमात्रेऽपि वर्तते गुणिनि च वर्तते यदा गुणमात्रम् इह स्त्रीत्वं स्त्री शब्देन उच्यते तदा द्रव्यवाचिनः प्रातिपदिक स्त्रीत्वत्वे टावादयः स्यात् स्त्रीत्वं प्रत्यार्थः स्यात् इति पक्षः सम्पद्यते यदा तु स्त्रीत्वं द्रव्यं स्त्री शब्देन उच्यते तदा परं पक्षद्वयं सम्भवति स्त्रीत्वोपलक्षित द्रव्यवाचिनः प्रातिपदिकात् टावादयः भवन्ति स्त्री समानाधिकरण पक्ष संभवः अथ स्त्रीत्व युक्त द्रव्यवाचिनः अंगीकृत स्त्रीत्वात् प्रातिपदिकात् यदा इत्थं पक्षं स्वीकृतः प्रकृत्यर्थ विशेषण पक्ष संभव इत्थं पक्षद्वयं भवति
अतः अत्र विषये कः पक्षः ज्यायान् इति जिज्ञासायाम् अत्र वार्तिकं वर्तते। स्त्रियाम् इति स्त्रिर्थाभिधाने चेट्टावादयः द्विवचन बहुवचनानेक प्रत्ययानुपपत्तिः। स्त्रियाम् इति स्त्रिर्थाभिधाने चेट्टावादयः भवन्ति इति अर्थः क्रियते। अर्थात स्त्रियां विधेयायां प्रातिपदिकाट्टावादयः भवन्ति इति अर्थः चेत् क्रियते तदा द्विवचन बहुवचनयोः अनुपपत्तिः स्यात्। एक वचनेन विस्त्र्याभिधानं स्यात्। स्त्रीत्व जाति विशिष्टस्य ज्ञानं कर्तुं शक्नुयात् तर्हि एक वचनमेव स्यात्। द्विवचनस्य बहुवचनस्य उपपत्तिः न भवितुमर्हेत्। कुमार्यौ कुमार्यः किशोर्यौ किशोर्यः इति प्रयोगाः न स्युः। किं कारणम्? यतोहि द्वित्वविवक्षां द्विवचनं बहुत्वविवक्षां बहुवचनं तु भवत्येव। तर्हि द्विवचनस्यापि रूपं स्यात् बहुवचनस्यापि रूपं स्यात्। अत्र कथं भवान् वदति द्विवचन बहुवचनयोः अनुपपत्तिः उच्यते? तस्य कारणं भवति यतो स्त्रीत्व धर्मस्त्वेकः एव। सः धर्मः एकस्यां वा स्यात्। तत्र एकस्याम् अपि वर्तते द्वयोः अपि वर्तते बहुभिषु अपि वर्तते। तर्हि न काचन हानिः। एकत्वात् स्त्रीत्वस्य एकोऽयम् अर्थः। स्त्रीत्वं नाम तस्य एकत्वात् एकवचनमेव स्यात्। एकवचनमेव प्राप्नोति। अग्रे तत्र द्वितीयः दोषः अत्र दीयते। अनेक प्रत्ययानुपपत्तिश्च। अनेकश्च प्रत्ययः नोपपद्यते। एकः एव प्रत्ययः स्यात्। यथा गर्ग शब्दः तस्मात् गर्गादिभ्यो यञ् इति सूत्रेण अत्र यञ् प्रत्ययो भवति गार्ग्या इति भवति। गार्ग्या इति भवति। तत्र एकः एव प्रत्ययः स्यात् यञ् प्रत्ययः। फ इति प्रत्ययः न स्यात् गार्ग्याणि इत्यत्र। कारीषगन्ध्यः कालितरा अत्रापि तथैव स्यात्। किं कारणम्? एकत्वात् स्त्रीत्वस्य। स्त्रीत्वं तु एकमेव वर्तते। तस्य ज्ञानं प्रथमेन प्रत्ययेनैव कृतं। द्वितीयस्य प्रत्ययस्य विधानस्य का आवश्यकता है? एकः अयम् अर्थः स्त्रीत्वानां तस्य एकेन उक्तत्वात् द्वितीयस्य प्रयोगेण न भवितव्यम्। किं कारणम्? उक्तार्थानाम् अप्रयोगः। यदा एकेन प्रत्ययेन पूर्वेण प्रत्ययेन सः अर्थः उक्तः तस्यैव अर्थस्य प्रत्यायनाय द्वितीयः प्रत्ययः न उपपद्यते न सिद्ध्यति न उपतिष्ठते एवं रूपेण। तदा उच्यते स्त्र्यर्थस्य च प्रातिपदिकार्थत्वात् स्त्रियाम् इति लिंगानुपपत्ति। अपरोऽपि दोषः भवति। स्त्र्यर्थस्य प्रातिपदिकार्थत्वात्। स्त्र्यर्थः किमर्थं वर्तते? प्रातिपदिकार्थः। स्त्र्यर्थस्य प्रातिपदिकार्थत्वात् स्त्रियाम् इति ईकारः न प्राप्नोति। स्त्रियाम् सूत्रेण अत्र ईकारः न भवितुमर्हति। यतोहि अत्र यथा स्त्री शब्दस्य निष्पत्तिः अत्र स्त्यै धातोः ड्रट् प्रत्ययः स्त्रियां भवति। तेन स्त्र इति शब्दः निष्पद्यते। अट्टिढ्ढाणे इति घीप् न स्यात्। ड्रट् प्रत्ययान्तेन स्त्र शब्देन एव स्त्रीत्वस्य अर्थस्य अभिधानात् अत्र टित्वात् टिढ्ढाणि सूत्रेण घीप् प्रत्ययः न स्यात्। स्त्री शब्दस्यैव निष्पत्तिर्न भवितुमर्हति। तदा उच्यते अस्तु तर्हि स्त्रियाम् अभिधेयां टाबाधयः भवन्ति इति पक्षः नाङ्गीक्रियते। स्त्री समानाधिकरणात् प्रातिपदिकात् टाबादयः इत्यर्थः स्वीक्रियते। अस्तु तर्हि स्त्री समानाधिकरणात् प्रातिपदिकात् इति। अत्रापि आक्षेपः भवति। स्त्री समानाधिकरणे चेत् भूतादिषु अतिप्रसङ्गः। स्त्री समानाधिकरण प्रातिपदिकात् इति एवं भवान् वदति चेत् भूतादिषु अतिप्रसङ्गः। भूतकाले भूतम् इयं ब्राह्मणी, कारणम् इयं ब्राह्मणी, आवपनम् इयम् उष्ट्रिका एवं।
तत्र स्त्रीत्वोपलक्षित ब्राह्मणी वृत्तित्वात् भूत शब्दस्य तत्समानाधिकरण्यात् तत् स्त्री प्रत्यय प्रसंगः भवितुमर्हेत्। अत्र एवं भूतादिषु अतिक् प्रसंगः। भूतम् इयं ब्राह्मणी इत्यत्र एवं कारणम् इयं ब्राह्मणी आवपनम् इयम् उष्ट्रिका अत्र दोषः। अत्र ङीपादेः अत्र स्थितिः स्यात्। अग्रे तत्र स्त्यर्थाभिधाने पुनष्टावादिषु सत्सु, स्त्यर्थाभिधाने पुनः टावादिषु सत्सु इह तावत् भूतम् इयं ब्राह्मणी नात्र स्त्रीत्वं विवक्षितं किं तर्हि पौतन्यं विवक्षितम्। कारणम् इयं ब्राह्मणी इत्यत्र नात्र स्त्रीत्वं विवक्षितं किं तर्हि प्राधान्यं विवक्षितम्। अपपरम् इयम् उष्टिका इत्यत्र नात्र स्त्रीत्वं विवक्षितं किं तर्हि संभवनं विवक्षितम्। अर्थात अत्र भूतम् इयं ब्राह्मणी इत्यत्र स्त्रीत्वं न विवक्षितं किं तर्हि पौतन्यानुपूतरात्वं पिशाचवत्ता पिशाचता अत्र सूच्यते। वाचित्व अत्र तद्वाचि भूत शब्दः नित्य नपुंसकः वर्तते। एवं आवपनं भाजन विशेषः पात्र विशेषः एवं रूपेण अत्र स्थितिरस्ति। अग्रे तावत् षट् संज्ञकेभ्यश्च प्रतिषेधः, षट् संज्ञकेभ्यः प्रतिषेधः वक्तव्यः। अर्थात् षट् संज्ञकेभ्यः अपि टावादयः न सन्तु, तेषां तद्वाचकत्वं न भवेत्। तदर्थमपि यथा पञ्चब्राह्मणः तु पञ्चाः ब्राह्मण्याः इति रूपं न स्यात्, दशाः ब्राह्मण्याः इति रूपं न स्यात्। अर्थात् अत्र ये शब्दाः संख्यावाचिनः तेभ्यः टावादीनां तत्र निषेधस्य इत्यपि कल्पनीयः स्यात्। अग्रे तत्र उच्यते स्त्रीर्थ्याभिधाने पुनः टावादि षत्सु नात्र स्त्रीत्वं विवक्षितम्। किन्तु प्रथम पक्षे स्त्रीर्थ्याभिधाने तत्र टावादिषु सत्सु नात्र स्त्रीत्वं विवक्षितं न भवति किं तर्हि भेदो विवक्षतः संख्या भेदः विवक्षितः, भेदः विवक्षितः भवति। ये च स्त्री इकारो न प्राप्नोति न हि तेन एवं तस्य सामानाधिकरणमस्ति। अत्र स्त्री शब्देपि इकारः न प्राप्नोति कथं तत्र सामानाधिकरण्याभावात्। न हि तेनेति इति विषये कैयटः अत्र विचारयति। स्त्री शब्द सामानाधिकरण ब्राह्मणादिषु स्त्री प्रत्ययः सिद्ध्यति। स्त्री शब्दे तु पदान्तर प्रयोगाभावात् ब्रह्मण्यादि पदापेक्षाभावाच्च प्रत्ययः न प्राप्नोति इत्यर्थः। अत्र ब्राह्मण्याद्यपेक्ष शब्दात् प्रत्ययः क्रियते तदेतराश्रय दोषापत्ति तत्प्रत्ययोत्पत्तौ परस्परापेक्षणात्। एवं रूपेण स्त्री शब्दान् ङीपि सामानाधिकरण तदधिकार स्त्री प्रत्यय ब्राह्मण्यादि सिद्धि तत्सामानाधिकार स्त्र शब्दात् प्रत्यय एवं रूपेण अत्र आपत्ति आयाति यस्य विषये तत्र चर्चा कृता वर्तते पूर्वमेव। इत्थम् अत्र कश्चन शोभनः विचारः प्रकटितः भगवता भाष्यकारेण तस्य व्याख्यात्रा कैयटेन। अग्रे तावत् वार्तिकं वर्तते सिद्धांत वार्तिकं तत्सि सिद्धं तु स्त्रियाः प्रातिपदिक विशेषणत्वात् स्वार्थे टावादयः। स्त्रियाम् इति प्रातिपदिक विशेषणं स्वीक्रियते। सिद्धमेतत् कथं स्त्रियाः प्रातिपदिक विशेषणत्वात् स्त्रियाम् इति यः अधिकारः स प्रातिपदिकस्य विशेषणं भवति। प्रातिपदिक विशेषणं स्त्रीग्रहणं टावादयः कीदृशाः स्वार्थिकाः ते कमपि भिन्नम् अर्थं न कथयन्ति। नैव विज्ञाते स्त्रियां विधेयायाम् इति नापि स्त्री सामानाधिकरणं किं तर्हि स्त्रियां यत् प्रातिपदिकं स्त्रियां विद्यमानं यत् प्रातिपदिकं वर्तते तस्मात् टावादयः भवन्ति। कस्मिन् अर्थे स्वार्थे भवन्ति, स्वार्थेन प्रातिपदिकार्थे। एवं रूपेण अत्र भूयान् विचारः संजातः। अग्रेपि
तत्र कश्चन शोभनः विचारः वर्तते तस्य विषये वयम् आगामिनि दिने चिन्तयामः। अत्रैव अस्माभिः विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।